తెమ్మను ఆయన ప్యాంట్ మీద ఉన్నాడు డ్రెస్ ఇదంతా క్లీన్ చేసాను వైరు పెట్టేసి కొబ్బరి మంటలు పడేసేసి మొత్తం ముందు అంతకోండి నన్ను ఎడిటింగ్ గిన్నె ఒకటి కడిగించేసాయి సార్ ఏం లేదు ఇంత బండి లేదు. ఈ షడంగురాలు పెట్టాలా ఈ త్రంగురాలు ఉంటాయి. కొంచెం భయపడతా లాగేసి ఆ కూరని తీసుకోవాలి.
सर्वविघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थं पूजोदो यत्सदातरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदस्थो भगवान् मङ्गलाय तनो हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दे वर्ष्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते నారాయణ ఇందులో మైక్ పీస్ దాని కింద ఉండదు పీసు బాలది టేబుల్ కింద ఉంటుంది పై దాంట్లోనే ఉండదు మైక్ కూడా అట్లే రెండు సెల్లు కూడా ఉంటాయి చూడు లూజ్గా श्री लक्ष्मी नारायणाभ्यां नमः मां महेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सजीवृन्दराभ्यां नमः आनन्ददेवदिष्टाभ्यां नमः श्री सीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः आदित्यादिनवग्रहेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः आजम्य प्राणानायम्या हस्तं प्रक्षाल्य हस्तं प्रक्षाल्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः हस्तं प्रक्षाल्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः कृष्णवाय नमः वरदोदराय नमः निर्विघ्नाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः मन्दराभाय नमः दामोदराय नमः शङ्कराचार्याय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निर्धाय नमः वृषोत्तमाय नमः धोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतपिशाचाः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्म समारभेत प्रणवस्य परब्रह्म ऋषि परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् आपो ज्योतिर्दं रतं ब्रह्मभूर्भुवस्वरोम् शुभाभ्यां शुभेशो मुहूर्त्याच्च ब्रह्मणः द्विदेवरार्थे श्रीश्वेतवरः कल्पे वैवस्वतमन्वन्तरे कलियुगे कलिप्रथमोचरणे भरतवर्षे भरतखण्डे जम्बोद्वीपे दण्डकारण्ये देशे गोदावर्याः दक्षिणे तीरे शालवादिके बोधावतारे रामक्षेत्रे अस्मिन् मृतभारिका चान्द्रमानेन प्रभादेवित्य संवत्सराणां मध्ये स्वस्ति श्री क्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे नवम्यान्ततो वासरावासरस्तोऽद्यवासरः मन्दवासरे आर्द्रानक्षत्रे आयुष्मानयोगे कौलवकर्णे वङ्गुलग्रहगणविषयन्विष्टायां शुभतिथौ धर्मग्लानि अभ्युत्थान धर्मसंस्थापनद्वारा प्राणिसद्भाव विश्वकल्याणसिद्ध्यर्थम् गोत्रोत्पन्नस्य वसिष्ठमहर्षि गोत्रोत्पन्नस्य तिरुपति नामधेयस्य धर्मकान्तायाः कृष्णवेणी नाम्नीं चैतन्यकुमार नामधेयस्य धर्मकान्तायाः स्वप्नकुमारी नाम्नीं गौतम महर्षि गोत्रोत्पन्नस्य बालकृष्ण नामधेयस्य ज्योत्स्ना नाम्नीं नमस्वी नाम्नीं सहकुटुम्बानां
सहकुटुम्बानाम् अस्य स्थित नानागोत्रेभ्यः नानानामेभ्यः सहकुटुम्बानाम् अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं आध्यात्मिक आदिभौतिक आदिदैविक तापत्रय निवारणार्थं चिंतित मनोरथ सिद्ध्यर्थं मम इष्टदेवता कुलदेवता संपूर्ण अनुग्रह सिद्ध्यर्थं कायिक वाचिक मानसिक सांसर्गिक त्रिविध ताप निरसन पूर्वक अखंडित ऐश्वर्य प्राप्त्यर्थं मम शरीरे उत्पन्न उत्पत्स्यमान वात कफ पित्त ज्वरादि नानाविध रोग निरसन पूर्वक दृढ़गात्रता सिद्ध्यर्थं मम सर्वविध आटंक निरसन पूर्वक शत्रुपराजय सिद्ध्यर्थं मम कुंडल्यां स्थित आदित्यादि नवानां ग्रहाणां मध्ये यो दोष समजनि तद्दोष परिहार पूर्वक अखंडित एकादश स्थानवत फल प्राप्त्यर्थं श्री पार्वती परमेश्वर संपूर्ण अनुग्रह सिद्ध्यर्थं अस्य देवालये दिन अभिवृद्धि प्राप्त्यर्थं श्री विजयदुर्गा महादेवी संपूर्ण अनुग्रह सिद्ध्यर्थं प्रथम दिने वार्षिक उत्सव अंगत्वेन प्रथम दिने स्थापित ब्रह्मादिमंडल देवता सहित योगिनी मंडल देवता सहित वास्तुमंडल देवता सहित क्षेत्रपाल देवता सहित मुख्य देवता आदित्यादि नवग्रह देवता सहित ब्रह्मादि मंडल देवता सहित श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी त्रिगुणात्मिका जगदम्बा संपूर्ण अनुग्रह सिद्ध्यर्थं स्थित आदित्यादि नवग्रह देवता सहित पार्वती परमेश्वर देवता सहित गणाधिपति सहित विजयदुर्गा महादेवी संपूर्ण अनुग्रह सिद्ध्यर्थं तत्तत् देवता आवाहन पूर्वक हवन चंडी हवन सहित अस्य स्थले शान्त्यर्थं वृद्ध्यर्थं अभ्युदयार्थं आयुः काम्यार्थ फल सिद्ध्यर्थं स्वस्ति पुण्याः वाचन मातृका पूजन महा गणाधिपति पूजन आख्यं कलश आराधनञ्च करिष्ये तुझा फोन कुठे लाईव्ह आला ना फोन बॅग
कर्म करिष्ये निर्विघ्नदातन्यर्थं महागणपतिस्मरणं करिष्ये ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोदभिस्सेदसादनं महागणाधिपतये नमः प्रार्थनापूर्वकनमस्काराणि समर्पयामि नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परिपादुकाभ्यः आचार्यसिद्धेश्वरपादुकाभ्यो नमोऽस्तु लक्ष्मीपदपादुकाभ्यः श्रीगुरुपरमगुरुपरमेयुक्तिरुसद्गुरुपादुकाभ्यो नमो नमः। पृथ्वीति मन्त्रस्य मेरुपृष्ठऋषि कुर्मो देवता छन्दः आसने विनियोगः ॐ पृथ्वीद्व्याद्रतालोकादेवी त्वं विष्णुरादृता पञ्चधारे मा देवी पवित्रं गुरुजातनं कर्मभूम्यै नमः वेदभूम्यै नमः भारतभूम्यै नमः सकलपूजार्थे गन्धाक्षत पुष्पाणि समर्पयामि अपसर्पन्तु ये भूता भूमसमुत्तदाः ये भूता विघ्नकर्तारस्ते गच्छन्ति शिवात्या नवग्रामन्तु भूतानि विशाचा सर्वतो दिशं सर्वेषानुरोधेन पूजाकर्म समारभेत तीक्ष्णदंशमहाकाय कल्पान्तधनोपमा भैरवाय नमस्तुभ्यानुदान्तातुमर्हसि भैरवं नमस्कृत्य देवाः आयान्तो यादधानापयान्तो विष्णो देवयजनो रक्षस्व भूमौ प्रादेशं कुर्यात् कलशाराधनं करिष्ये कलशाराधनं करिष्ये ॐ कलशस्य मुखे विष्णुगर्भे रुद्रसमाश्रितः मूले तत्र सुतो ब्रह्मा मध्ये मातृणाकृताः कुक्षोदसागरः सर्वे सुप्तद्वीपावसुन्धर ऋग्वेदोऽथर्ववेद सामवेद अथर्वणः अङ्गैश्वेता सर्वे कलशान् समाश्रिताः अत्र गायत्री सावित्री शान्तिपुटे करे तथा आयान्तु देवपूजार्थं दुर्दक्षैकारकाः गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरि जलेऽस्मिन् सन्निधिं कुरु वरुणाय नमः आपो वा इदगो सर्वं विश्वाभूतान्यापः प्राणावाहापः पशवहापो नमापो नतमापः सम्राडापो विराडापः स्मराडापश्छन्दापस्यापोज्यो देवस्यापो यजोगस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्तु परापपोम् गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरि जलेऽस्मिन् सन्निधिं कुरु वरुणाय नमः सकलपूजार्थे गन्धाक्षतपुष्पाणि समर्पयामि भागवार्थं देवानां गमनार्थं गुरुगण्डानुमन्त्र देवता पानलाञ्जनं घण्टिकायै नमः घण्टिकायै नमः घण्टिकायै नमः सकलपूजार्थे गन्धाक्षतपुष्पाणि समर्पयामि घण्टिकायै नमः सकलपूजार्थे गन्धाक्षतपुष्पाणि समर्पयामि गन्धाक्षतपुष्पाणि समर्पयामि शङ्खादौ चन्द्रदेवत्यं कुक्षो वर्णदेवता पृष्ठे प्रजापते अङ्गे गङ्गा सरस्वती पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात् कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स्वाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु अथ पूजनीय देवता ध्यानम् गणानात्माशोनुगोत्समतो गणपतिर्जगति गणपत्यावाहने विनियोगः ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोदभिस्सेदसादनं गौरीर्मिमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुःपदे अष्टापदे नवपदे तु भूमिषे सहस्राक्षरागमे व्योमन्ना गौरीगणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि असनीते पुनरस्माद्विदक्षः पुनः प्राणवहनो आदेशभोगं जवः पश्येम सूर्यमुच्चरन् दौनपदे मृळया आनस्वस्ति अमृतं वै प्राणामृतमापः प्राणानेव यथा स्थानं पह्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु महागणाधिपतये नमः गौरीगणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि
गौरी गणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थे अक्षतानि समर्पयामि गौरी गणाधिपतये नमः पादयोः पाद्यं समर्पयामि गौरी गणाधिपतये नमः हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि गौरी गणाधिपतये नमः उपचारिकस्नानम् आपोहिष्टामयो भवतान ऊर्जे दधातना योगशब्दस्य भाजे देहनः आतरङ्गमामोयसक्षयाय जन्मथा गौरी गणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि ओम नमस्ते गणपतये देव केवलं कर्तासि देव केवलं हर्तासि साक्षादात्मासि नित्यं सत्यं वच्मि अवतारम् अनाकारम् अमानुजानम् अवशिष्यं ज्ञानमयो विज्ञानमयोऽसि जगति तन्वत्तस्तिष्ठति जगति तन्वयि प्रत्येति चत्वारि वा आत्मदानि देहत्रयातीतः मूलाधारे स्थितोऽसि नित्यम् आयोगिनो ध्यायन्ति नित्यम् पूर्वमुच्चारे वर्णादेवेन तदनन्तरम् अर्थेन्दुलदितम् एतत्तममनस्वरूपम् मध्यमरूपम् अन्तररूपम् गणपतिर्देवता एकदन्ताय विद्महे वक्रतुण्डाय धीमहि एकदन्तं चतुर्हस्तं भाषमं वशधारिणम् लम्बोदरं शूर्पकर्णकं रक्तवासतम् देवं जगत्कारणमच्युतम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः गणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि शुद्ध आचमनीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि अधिष्ठार्थे अक्षतानि समर्पयामि वस्त्रं समर्पयामि यज्ञोपवीतं परिकल्पयामि गन्धद्वारान्तराधरिका नित्यपुष्टानि गणेशिनि गौरी गणाधिपतये नमः गन्धान् धारयामि कुङ्कुमचूर्णानि समर्पयामि पुष्पैः पूजयामि गौरी गणाधिपतये नमः अनिर्भवोमे प्रियेतु माहत्याया हेतुं परिपादमानः विद्वान् परिपादविश्वतः या गङ्गौर्यातने बालया रागाय सरस्वती गौरी गणाधिपतये नमः निद्रा कुङ्कुमचूर्णानि समर्पयामि पुष्पैः पूजयामि ओम सुमुखाय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम विजयाय नमः ओम लोकवेतवे नमः बालचन्द्राय नमः ओम वेदमाय नमः सुन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः कुमारगुरवे नमः गौर्यै नमः पद्माय नमः नित्यै नमः मेधाय नमः सावित्र्यै नमः विजयाय नमः जयाय नमः देवसेनाय नमः स्वधाय नमः स्वाहाय नमः मातृभ्यो नमः लोकमातृभ्यो नमः धृत्यै नमः पुष्ट्यै नमः तुष्ट्यै नमः यजमानस्य कुलदेवताय नमः ब्राह्म्यै नमः माहेश्वर्यै नमः गोपाय नमः वैष्णव्यै नमः वाराह्यै नमः इन्द्राण्यै नमः चामुण्डाय नमः गणपतये नमः दुर्गाय नमः केन्द्रपालकाय नमः नानाविध परिमलपत्रपुष्पाणि समर्पयामि दिव्यधूपमाघ्रापयामि गौरी गणाधिपतये नमः
यक्षदीपं दर्शयामि नैवेद्यं पुरतस्थापिता गौरी गणाधिपते नमः। रोक्षापरिगच्छ सिद्धन्वरदेन परिगञ्जयामि अमृतोपसन्नमस्य स्वाहा। ओम गौरी गणाधिपते नमः। ओम प्राणाय स्वाहा, ओम पानाय स्वाहा, ओम व्यानाय स्वाहा, ओम प्राणाय स्वाहा, ओम प्राणाय स्वाहा। ब्रह्मणे नमः। नैवेद्यं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, मुखप्रक्षालनं समर्पयामि, करोद्वर्धनार्थे चन्दनं समर्पयामि, मुखवादार्थे पूगीफलताम्बूलं समर्पयामि, नीराञ्जनदीपं दर्शयामि। गौरी गणाधिपतये नमः। मङ्गलनीराञ्जनदीपं गणाधिपतये नमः। रक्षान्धारयामि मंत्रपुष्पाञ्जलिः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। महागणाधिपतये नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि, नमस्कारं करोमि। मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावकं सकं विलासिलोकरक्षकं अनायकैकनायकं विनाशिदेवनित्यकं सदाशुभाशुनाशकं नमामि तं विनायकं एतदादिशेखरं नभोजितार्कभास्वरं नमत्सुराय निर्जरं तथापितापसुधरं महेश्वरं गणेश्वरं गणेश्वरं महेश्वरं गमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेशरोदरं वरं वरे भद्रमक्षरं उदाकरं क्षमाकरं उदाकरं यशस्करं महत्करं नमस्कृतां नमस्करोमि भास्वरम् अहिंजनाद्यमाचरं तिरन्तलोक्तिभाजनं पुरारि पूर्वनन्दनं कारणं भजे पुराणवारणं हन्तकाब्दहन्तकाब्दहन्तकाब्दरात्मजं वैद्यरूपमन्तहीनमन्तराय कुन्तरं रमणेरन्तरं वसन्तमेव योगिनां तमेकं तमेव तं विचिन्तयामि सन्ततं महागणेशमञ्जरत्नमादरेण योगहं प्रजल्पति प्रभातके कृतेश्वरं गणेश्वरम् अरोगतामदोषतां तु माहितीं तु पुत्रतां प्रमायकाय नष्टभूते योगिराय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां। अनन्य वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कार्यं मे सिद्धिं आयातु प्रसन्ने त्वयि धातरि विघ्नानि नाशं आयातु सर्वाणि सुरनायक शत्रूणां बुद्धिनाशोऽस्तु मित्राणाम् अभयं कुरु इति विज्ञाप्य देवेश प्रणमामि पुनः पुनः। వినాయకుడిని ప్రార్థన చేసుకుంటే ఎటువంటి విఘ్నాలు రాకుండా చూసుకోండి.
महागणाधिपतये नमः प्रार्थनापूर्वक नमस्काराणि समर्पयामि अनेन कृतपूजनेन भगवान् सर्वात्मकः सर्वं श्री महागणाधिपतिः सुप्रीणातु సార్ చిన్న స్టూల్ ఉందా అక్కడ చిన్న స్టూల్ గీడ ఉంది కుర్చీ వెనకాల अनेन कृतपूजनेन भगवान् सर्वात्मकः सर्वं श्री महागणाधिपतिः सुप्रीणातु तत्सदकृष्णार्पणमस्तु यजमानस्य महागणाधिपतिः प्रसादशिरसा गृह्णीयात् सहस्रवर्मादेवी शतमूला शताङ्कुरा सर्वगं हरतु मे पापमूर्वादुःस्वप्ननाशिनी यस्य वाक्यं दरिद्रेण उच्यते सा देवता दक्षर्णवानच्छन्दः पुण्याः वाचने विनियोगः ॐ महीद्यो पृथिवीजने मयद्यम्यविक्षदाम् संवदन्ते सोमेन साराज्ञा धावति पवित्रे वृषच्यते गङ्गे यमुने सरस्वती द्रसोमोषधा प्रश्न्या द्वारान्तराधर्षा नित्यपुष्टाकरीशिनी काण्डात् बृहन्ते पुरुषः परिषपरि अश्वत्थेवो निषदनं वर्णेवो विशदस्कृता या फलनेर्या फला पुष्पायाश्च पुष्पिनीः परिरत्तानि दाशुषे सुवादितविदा भगाः हिरण्यरूपस्य हिरण्यचन्द्रपानभासेद हिरण्यवर्णः सुवासाः परिवेदनागात् संशयान् प्रतिजायमानः पूर्णादर्विपराः पतुपोर्णा पुनरापदा तत्त्वायामि ब्रह्मणां नमनस्पदाशास्ते जमानोभिर्भिः वरुणाय नमः वरुणं साङ्गं सपरिवारं सायुधं सशक्तिकम् आवाहयामि स्थापयामि पूजयामि वरुणाय नमः अरुणाय नमः वरुणाय नमः ऋतुकालोद्भव पुष्पाणि समर्पयामि वरुणाय नमः सपेज्याय नमः रुद्राकुङ्कुमानि समर्पयामि स्थापितधूपमाघ्रापयामि स्थापितदीपं दर्शयामि नैवेद्यं प्रोक्षावृजच्च सुतन्वरदेन प्रजञ्जयामि अमृतो नमः स्वाहा ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः नैवेद्यं समर्पयामि वरुणाय नमः अवसेहेडो वरुण नमो भिर्वायद्देभिरेमः अविर्भिः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि अनेन कृतपूजनेन पंचोपचारपूजनेन भगवान् सर्वात्मकः सर्वं श्री कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः सर्वे सप्तद्वीपावसुन्धरा सर्वे कलशान्तसमाश्रिताः शान्त्यर्थं दुर्दक्षेकारकाः सर्वे तीर्थानिर्दानदाः आयान्तु शान्त्यर्थं दुर्दक्षेकारकाः सर्वे मातृदेवो
भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः ततः वनीकृतजालमण्डलमञ्जलं शिरस्याधाय दक्षिणे निवारण स्वर्णपूर्णकलशं धारयित्वा आशिषप्रार्थयते प्रार्थनामहे एतान् सत्याशिषः सन्तो तेनाय प्रमाणेन पुण्याहं दीर्घमाहायरस्तु तेनाय प्रमाणेन पुण्याहं दीर्घमाहायरस्तु ब्राह्मणास्ते वस्तु वस्तु सोमनीयम् अक्षतं जास्तु गन्धास्तु मङ्गल्यं जास्तु अक्षता पान्त्वायिष्वानि पान्तोषेयस्तु ताम्बूलानि पान्तोष्मणिमस्तु दक्षिणा पान्त महोदयं जास्तु यज्ञा सर्वयज्ञक्रियाकरणकर्मारम्भा शोभना प्रवर्तन्ते तमः मोङ्कारमालिङ्गनत्वा ऋग्यजस्रामाचर्वचर्मरजमतमुपद्धरणदात पुण्यं पुण्याहं वाचयिष्ये अस्य देवालये सदा एव शान्तिरस्तो पुष्टिरस्तो दुष्टिरस्तो वृद्धिरस्तो अविघ्नमस्तो आयुष्यमस्तो आरोग्यमस्तो शङ्करमास्तो कर्मसमृद्धिरस्तो धर्मसमृद्धिरस्तो वेदसमृद्धिरस्तो शास्त्रसमृद्धिरस्तो इष्टसम्पदस्तो ईशान्यां बहिर्देशे सर्वानिष्टरनसमस्तो यत्माबन्धप्रतिहतमस्तो यत्श्रेयस्तदस्तोत्तरे कर्मण्यविघ्नमस्तो उत्तरोत्तरमहारभ्यवृद्धिरस्तोत्तरात्तरान्या शुभाशोभना सम्पदन्ताम् इष्टाकामा सम्पदन्ताम् दिगर्मुहूर्त नक्षत्र संपदस्तो दिगर्मुहूर्त नक्षत्र ग्रह लग्नादेवता प्रियंतां दिगर्मुहूर्त नक्षत्र विग्रह देव प्रियंतां दुर्गा पांचाल्यो प्रियंतां मध्य प्रभा विदेवा प्रियंतां इंद्र पर्वता मृगना प्रियंतां माहे परिवर्गा मातर प्रियंतां वशिष्ठ प्रभा शग्ना प्रियंतां विजयस्कंदां व्याचार्य वेदा देवा दक्षिणाच प्रियंतां ब्रह्मण ब्राह्मणश प्रियंतां प्रधा मेधे प्रियंतां भगवती कात्यायनी प्रियंतां भगवती माहेश्वरी प्रियदां भगवती पुट्टगिरी प्रियदां भगवती दुट्टगिरी प्रियदां भगवती रुद्रगिरी प्रियदां भगवती वृद्धगिरी प्रियदां भगवन्तो विघ्ननायको प्रियदां भगवान् स्वामी महाजैन सुपत्नीक सुदत सुभाषित सर्वस्थानिगत प्रियदां हरिहरे निर्भा प्रियदां सर्वा ग्राम देवता प्रियदां सर्वा कुलदेवता प्रियदां सर्वा वास्तुदेवता प्रियदां बहिर्पहादा ब्रह्मद्विषादा परिबद्धनः सकर्मण विघ्नकर्तारः चतुरहुपरामयान्तो शाम्यन्तु गौराणि शाम्यन्तु बाबानि शामन्वेतयः शिवानि वर्धन्तां शिवाव सन्तो शिवानि तव सन्तो शिवाते सन्तो शिवादिद सन्तो शिवा औषध सन्तो रात्रे शिवे स्यादां निगामे निगामेन भजन्यो परिदवलिन्यो दुर्गत भजन्तां योगक्षेमण कल्पनान् ग्राङ्गानिगत बृहस्पति शनीश्वर राहुके सोमसहादि ब्रह्मा सर्वे ग्रहाः प्रियतां भगवान् नारायण प्रियतां भगवान् पर्यज्ञ प्रियतां प्रियतां भगवान् स्वामी महासेनः यहागारान् वाचयिष्ये वाच्यताम् उद्गादेव सुतनेता भगायत ब्रह्मपुत्रैव समने जनौषधे मृगेशे भवाजे शुभनेर्विद्याः सर्वलोमानजगणे भद्रमावत विश्वलोमानजगणे पुण्यमावदा याज्ञयाजित प्रतिकरणयाज्ञापदेव लक्ष्मे पुण्यामेव न लक्ष्मे सम्भावत पुण्यालक्ष्मे संस्कृते यदा वै सूर्य उदेति नक्षत्रनेति यावदरत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् गुरुवेद कार्येत्या ज्ञानमेव गुरुते कुटुंबे महाजनान् वस्तुर्बानाय शर्वजन्मेक्षमानाय अद्यकर्ष्यमान विजय दुर्गा वार्षिकोत्सवाङ्गत्वेन पुण्याहं भवन्तो ब्रुवन्तो
मुद्याहम् ओम मुद्याहम् ओम मुद्याहम् वायुः प्रवाहमे सोमम् स्वस्य भुवनस्य स्पतिः बृहस्पतिः सर्वागणम् स्वस्यादित्यादो भवन्तनः आदित्योदयनीय पथ्ये वेदस्वस्यां प्रयातिपथ्यां स्वस्तुमभ्यज्यन्ति स्वस्य वेदप्रेत्य स्वस्तुज्यन्ते स्वस्तुज्यन्ते स्वस्य न इन्द्रो वृद्धश्रवाः स्वस्य न पूषा विश्ववेदाः स्वस्य नत्तारिक्षवारिक्षरेभिः स्वस्य नो बृहस्पतिर्दधातु अष्टो देवामतो सौम्यासः चतुस्रो देवेन्द्रान्विषाः ते यज्ञम् वाहाचरन्तपुरस्तात् संवत्सरेण मुण्डदुर्गस्वस्ति सागुणमिने महाजनानमस्कर्माणाय आशीर्वचनवेक्षमाणाय अद्य करिष्यमाण सङ्कल्पिताख्यसकर्मणः स्वस्तिं भवन्तो ब्रुवन्तो आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति यशोनुभग्मं दिवान् वन्दयात् वदाशोकाश्विनात् कामं प्राह सर्वान् प्रथमोदयात् तदं वै दैजशैव पुरस्तात् पर्यभूत् छन्दोभिर्मध्योदक्षरैर्वृक्षात् गायत्र्या सर्वतो द्वादशाहं परिभूय सर्वान् ऋतुमान् सर्वान् ऋतुमानयते वं वेद स्वाहव्यैर्वसोमसद्यामित्रदेव मित्रदैर्नोऽस्तु पुराणार्पितामनिन्द्रः कृतञ्जीवेव जगदस्तवीराः त्रीणि वै देवानां प्रधानि त्रीणि छन्दागुं त्रीणि तवनानि त्रयैवे लोकाः प्रत्यामेव तद्येषु लोकेषु प्रजशिक्षति साकुटुम्बिने महाजनानुमस्कर्माणाय शर्वजर्वेक्षमाणाय अद्यकरिष्यमाण संकल्पिताख्यसकर्मणः ऋद्धिं भवन्तो प्रमन्तो कर्मरुद्धतां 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 श्रीराधश्रिया यस्य वयोगाचरित्रभ्यो ददाति विजय दुर्गा वार्षिकोत्सवांगत्वेन श्रीरस्मितमन्तो प्रमन्तो विप्रामन्तत्वाने वयोषाः कल्याण्या आस्वयमानातो साकुटुम्बिने महाजनानमस्कर्माणाय आशीर्वचनवेक्षमाणाय अद्यकरिष्यमाण सङ्कल्पिताख्यसकर्मणः कल्याणं भवन्तो प्रमन्तो अस्तु कल्याणमस्तु कल्याणमस्तु कल्याणं वर्षन्तं सम्पूर्णमस्तु वशिष्ठ महर्षि गोत्रं गोत्राभिवृद्धिरस्तु राजवंशं वंशाभिवृद्धिरस्तु कर्माङ्गश्री विजय दुर्गाः प्रीयन्ताम् तदप्येष श्लोको वेदो मृतप्रवेशारो मृतस्याताङ्गत्रे काविक्षदुर्गामप्रे विष्णुदेव समासदयति ततः उत्तरकमकं సౌజన్య అక్కడ నీళ్ళు ताभ्यान्धारन्दनं सन्ततं पात्रेण चिन्तेदेभिर्मन्त्रैः वास्तवमात्मदे विजयानि यस्मान् स्वाहादेशान् विवो भवानः यद्वैव हेत्रदनो स्वजनो भवद्वदेशं जयस्पदे वास्तवमात्मदे प्रतरानेति यस्मान् अवाभिरक्वेः वृन्दो अजराः तस्मै सभ्येस्याः मुदेव मुद्रासुरिदिनोयस्व वास्तवमात्मदे कृपयाः संसुदाः नेतृत्वेमहि हृदयाः गाधपत्याः आहित्यमोदयो केशन्नो युजवः स्वस्वविस्तदाहारः समीपहावाः तोष्पदे विश्वाः उपाध्याः शरण्य सखाः पदेव येन्द्रः सुखं सुखं सुखम् अभिषेके पत्नी वा मतः येन देवाः पवित्रेण आत्मानं
अमृताभिषेको अस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु ब्राह्मणाय ऋत्विक्वर्णं च तथा च रक्षासूत्रं च पूजनं च करिष्ये रक्षासूत्रदेवताभ्यो नमः कुलपूजार्थे अक्षतपुष्पाणि समर्पयामि ओम येन बुद्धो बलिराजा दानवेन्द्रो महाबलः निकटनामे रक्षाबन्धनमुहूर्तस्तु एतत् सुमुहूर्तकाले सूर्यादीनां ग्रहाणाम् अत्यन्तानुकूल्यसिद्धिरस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते विश्वेत्ताते समनेषु प्रवाच्याय चकर्तमघमन्निन्द्रसन्पदे पारावदयत्परसन्धृतं वस्मवावृणाशरभाय ऋषिबन्धवे रक्षाबन्धनमुहूर्तस्सु मुहूर्तो अस्तु एतत्सु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता ఇలాంటి పూజ చేయాలంటే ಸರಿ ಒಟ್ಟಾಮ ಈಗ ಮಾಡಿಕೊಂಡು ಪಾರ್ಟಿಗೆ ನನಗೆ 300 ಕಾಯಿನ್ ఇట్లా పడేసి నాకు शस्करं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूवा सङ्गीर्णना आकाशमदर्नराणां सुमङ्गल्यं सततं दीर्घमायुः जमदग्निगोत्रोत्पन्नस्य कृष्णाशर्माहम् अस्मिन् वार्षिको विजयदुर्गा वार्षिकोत्सवाङ्गत्वेन ब्राह्मणाय ऋत्विक्वर्णं च करिष्ये ॐ जमदग्निगोत्रोत्पन्नहं कृष्णाशर्माहम् अस्मिन् सङ्कल्पितकर्मणि आचार्यं त्वामहं वृणे वृतोऽस्मि यथा ज्ञानदः कर्म करिष्यामः भारद्वाजगोत्रोद्भवं सवरज्येष्ठशर्माणम् अद्य सङ्कल्पित कर्माणि वृतोऽस्मि यथा ज्ञानदः कर्म करिष्यामः कुत्सगोत्रोत्पन्नस्य
सुनीलशर्माणम् अस्मिन् सङ्कल्पितकर्मणि उपाचार्यन् त्वामहं वृणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च कृष्णाय गोविन्दाय नमो नमः ॐ शतमानं भवति शताय पुरुषशतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठते ज्ञानतः कर्म करिष्यामः पुण्याः वाचनेन ఇక్కడ పెట్టారు యాంప్లిఫైడ్